मङ्गलं यादवेन्द्राय महनीयगुणाब्धये वसुदेवतनूजाय वासुदेवाय मङ्गलम् किरीटकुण्डलभ्राज तलङ्कर्यन्मुखश्रिये श्रीवत्सकौस्तुभोद्भासे वक्षसे चास्तु मङ्गलम् नीलाम्बुदनिकाशाय विद्युत्सदृशवाससे देवकी वसुदेवाभ्यां संस्तुतायास्तु मङ्गलम् ताभ्यां सम्प्रार्थितायाथ प्राकृतार्भकरूपिणे यशोदाय गृहं पित्रा प्रापितायास्तु मङ्गलम् पूतनासुपयः पान पेशलायासुरारिणे शकटासुरविध्वंसी पादपद्माय मङ्गलम् यशोदालोकिते स्वास्ये विश्वरूपप्रदर्शिने मायामानुषरूपाय माधवायास्तु मङ्गलम् तृणावर्तदनूजासु हारिणे शुभकारिणे वत्सासुरप्रभेत्रे च वत्सपालाय मङ्गलम् दामोदराय वीराय यमलार्जुनपातिने धात्राहृतानां वत्सानां रूपधत्रेस्तु मङ्गलम् ब्रह्मस्तुताय कृष्णाय कालीय फणनृत्तये द्वावाग्निरक्षिताशेष गोपालाय मङ्गलम् गोवर्धनाचलोद्धेत्रे गोपी क्रीडाभिलाषिने अञ्जला हृतवस्त्राणां सुप्रीतायास्तु मङ्गलम् सुदर्शनाख्यगन्धर्व शापमोक्षणकारिणे शङ्खचूडशिरोहर्त्रे भग्नाय मङ्गलम् गान्धिनी सुतसन्दृष्ट दिव्यरूपाय शौरिणे त्रिवक्रया प्रार्थिताय सुन्दराङ्गाय मङ्गलम् गन्धमाल्याम्बराढ्याय गजराजविमर्दिने चाणूरमुष्टिकप्राण हरिणे चास्तु मङ्गलम् कंसहन्त्रे जरासन्ध बलमर्दनकारिणे मधुरापुरवासाय महीधीराय मङ्गलम् मुचुकुन्दमहानन्द दायिने परमात्मने रुक्मिणी परिणेत्रे च सबलायास्तु मङ्गलम् द्वारकापुरवासाय हारनूपुरधारिणे सत्यभामा समेताय नरकघ्नाय मङ्गलम् बाणासुरकरच्छेत्रे भूतनाथस्तुताय च धर्माहुताय यागार्थे शर्मदायास्तु मङ्गलम् कारत्रिये जरासन्ध वधं भीमेन राजभिः मुक्तैः स्तुताय तत्पुत्र राज्यदायास्तु मङ्गलम् चैद्यतेजोपहत्रे च पाण्डवप्रियकारिणे कुचलेराय महाभाग्य दायिने तेस्तु मङ्गलम् देव्यष्टकसमादाय पुत्रपौत्रयुताय च षोडशस्त्रीसहस्रेस्तु संयुतायास्तु मङ्गलम् यशिष्टरक्षणपरः करुणाम्बुराशिः दुष्टासुरांश नृपतीन् विनिगृह्य शूरान् कंष्टादश अपनुदन् तरसा पृथिव्याः पुष्टिं ददातु स हरिः कुलदैवतं नः।